मानापमानयोस्तुल्यस्तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते। योस्तुल्यस् विसर्ग उच्चारण स मानापमानयोस्तुल्यस् तुल्यो मित्रारिपक्षयोः तुल्यो तुमिदाघात मित्रारि मिमिदाघात पामिद आघात पक्षयोः यो दीर्घमु विसर्ग उच्चारण हो योः तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी सर्वारम्भ रामिदाघात पक्कन माकी महाप्राणक्षमु भावत्तु सर्वारंभ परित्यागी रीमिदाघात चिवरिलो गी दीर्घमु परित्यागी सर्वारंभ परित्यागी गुणातीतः स उच्यते गुणाराणिलो पलिकेण तीतस् विसर्ग उच्चारण स गुणातीतस् स ह्रस्वमु वेंटने उच्यते ऊमिदाघात उच्यते गुणातीतस् उच्यते अनि मध्यलोन सानि मर्चिपोकूडदु गुणातीतस् स उच्यते गुणातीतस् स उच्यते पूर्ति श्लोकमु मानापमानयोस्तुल्यस्तुल्यो मित्रारिपक्षयोः सर्वारम्भपरित्यागी गुणातीतः स उच्यते।